ఓం వారాహి వారాహిదేవ్యై నమ రాత్రి పడుకునే ముందు ఈ వారాహి మంత్రమును నూట ఎనిమిది సార్లు జపించిన వినినా ఎలాంటి సమస్యలు ఉండవట ఓ అతిశయ ఓ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः तिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशय कार्यसिदिदाई नम अतिशय कार्यसिद्धिदाई नम अतिशय कार्यसिदिदाय नम

अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशय कार्यसिदिदाय नम ओ अतिशय कार्यसिद्धिदाई नम अतिशय कार्यसिद्धिदाई नम अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशय कार्यसिदिदाय नम ओ अतिशय कार्यसिद्धिदाई नम अतिशय कार्यसिद्धिदाई नम अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशय कार्यसिदिदाई नम ओ अतिशय कार्यसिद्धिदाई नम अतिशय कार्यसिदिदाय नम अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः

अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः

अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः ओ अतिशयकार्यसिद्धिदायै नमः अतिशयकार्यसिद्धिदायै नमः ॐ अतिशयकार्यसिद्धिदायै नमः शुभं भूयात्